प्रारम्भिकसमये तु पश्यामः चेत् तस्य उपाधिः भवति महाकवि नाम्ना इति अपि जनाः अपि वदन्ति, कविकुल ललाट मुकुटमणि इति अपि जनाः अपि वदन्ति, यतोहि अन्य कवीनाम् अपेक्षया एतस्य रचना अत्यन्त उत्कृष्टः भवति। दीपशिखा नाम्ना अपि परिचितः अपि सन्ति। पुनश्च कविता कामिनी विलास नाम्ना अपि प्रसिद्धं भवति। उपमा सम्राट नाम्ना अपि प्रसिद्धं भवति, यतोहि तस्य रचनासु अधिकाधिकः उपमा अलङ्कारस्य प्रयोगः दृश्यते, अतः उपमा सम्राट नाम्ना अपि प्रसिद्धः भवति एव। अतः पश्यामः चेत् कालिदासस्य सामान्यरूपेण यदि वृत्तान्तं महाकविः, कविकुलगुरुः, दीपशिखा, कविता कामिनी विलासः, उपमा सम्राट, रघुकारः, एवं प्रकारेण संपूर्णं तस्य परिचयात् पूर्वं तस्य उपाधयः सन्ति एव। इतोपि पश्यामः चेत् विक्रमादित्यस्य नवरत्नेषु अन्यतमः कश्चन पण्डितः आसीत् कालिदासः एव। विक्रमादित्यस्य नवपण्डिताः आसन्, तस्य नवपण्डितेषु एव नवरत्नेषु नवरत्न इत्युक्ते नवपण्डिताः, नवपण्डितः इति न वदन्ति, तस्मिन् समये नवरत्नः इति वदन्ति, यतोहि तेषां ज्ञानानुगुणं मणिसदृशः रत्नसदृशः आसन्, अतः नवरत्न इति तेषां कृते उपाधिः आसीत्। अतः विक्रमादित्यस्य नवरत्नेषु अन्यतमः कश्चन रत्नः आसीत् कालिदासः इति। कालिदासस्य जीवनसम्पर्के यदि चर्चां कुर्मः चेत् बहु कालः गच्छति एव, तस्य कृतयः अपि विविधाः सन्ति एव, अतः अधिकाधिक तस्य विषये चर्चां नास्ति एव जीवनवृत्तान्ततः। एतदेव अस्ति तस्य सामान्यरूपेण परिचयः। महाकविः, कविकुलगुरुः, दीपशिखा, कविता कामिनी विलासः, उपमा सम्राट, रघुकारः, एवं प्रकारेण तस्य सामान्य उपाधयः सन्ति एव। अलङ्काराणां विषये पश्यन्तु, तस्य रचनासु इतोपि किञ्चित् पश्यन्तु। छन्द यदि पश्यामः चेत् तस्य रचनासु अधिकाधिक पश्यामः चेत् तस्य सप्तकृतयः एव प्रसिद्धाः सन्ति। तेषु सप्तकृतिषु वयं छन्दानां विषये यदि पश्यामः चेत् उपजातिः अथवा अनुष्टुप् एतयोः छन्दयोः एव अधिकाधिकः प्रयोगः एव दृश्यते। संशयः नास्ति यत् तस्य रचनासु कस्य छन्दस्य अधिकाधिकः प्रयोगः उपजाति अथवा अनुष्टुप् एतयोः छन्दयोः एव अधिकाधिकः प्रयोगः भवति एव। अलङ्काराणां विषये पश्यामः चेत् अलङ्कारार्थमपि तस्य कृते उपाधिः अपि वर्तते, उपमा सम्राट् इति। उपमा अलङ्कारस्य एव अधिकाधिकः प्रयोगः एव दृश्यते। रीति पश्यामः चेत् वैदर्भीरीत्यः कविः आसीत्। गुणः पश्यामः चेत् प्रसादगुणस्य आसीत्। पुनश्च रस यदि पश्यामः चेत् शृङ्गाररसस्य एव अधिकाधिकः प्रयोगः भवति। भासस्य शृङ्गाररसः पुनश्च वीररसस्य अधिकाधिकः प्रयोगः, किन्तु अत्र पश्यामः चेत् केवलम् अधिकाधिकः शृङ्गाररसस्य एव प्रयोगः दृश्यते एव। यथा अभिज्ञानशाकुन्तलं भवतु तत्रापि शृङ्गाररसस्य प्रयोगः अस्ति एव। तस्य यदि जन्मवृत्तान्तं पश्यामः, यथा भासस्य जन्मवृत्तान्तं वयं निर्धारणं कर्तुं न शक्नुमः, निर्धारयितुं न शक्नुमः, तथैव कालिदासस्यपि जीवनवृत्तान्तं यदा वयं चर्चयामः तस्मिन् समये तस्य जन्मवृत्तान्तम् अपि वयं निर्धारणं कर्तुं न शक्नुमः एव। तस्यापि जन्मवृत्तान्तं तथैव भिन्नं भवति। जनवाणी भवति, जनश्रुति भवति, ईसापूर्व प्रथमशताब्दी इति जनानां मतं वर्तते एव। केवलं यदि प्रमाणरूपेण यदि वयं प्राप्स्यामः तर्हि केवलं कादम्बर्याः रचनाकारः वाणभट्टस्य एव जीवनचरित्रं वयं कादम्बरीतः प्राप्तुं शक्नुमः एव, अन्यथा अन्येषां प्राप्तं तथा न भवति एव। जाति पश्यामः चेत् ब्राह्मणजाते एव कविः आसीत् एव, ब्राह्मणजाति एव तस्य जन्मजाति आसीत् एव। पुनरेकवारं वदामि, छन्द तस्य अधिकाधिकः प्रयोगः भवति, उपजाति पुनश्च अनुष्टुप् छन्दयोः प्रयोगः। अलङ्कार पश्यामः चेत् उपमालङ्कारस्य अधिकाधिकः प्रयोगः भवति। वैदर्भीरीत्यः कविः अस्ति। गुण पश्यामः चेत् प्रसादगुणः एव अस्ति। एतस्य PDF अपि भवन्तः प्राप्स्यन्ति टेलिग्राम्तः। टेलिग्राम मध्ये काचित् समस्या परिदृश्यते, अतः तस्मात् कारणात् टेलिग्राम मध्ये सम्प्रति किमपि प्रेषयितुं न शक्नोमि, अन्यथा तु भवन्तः अपि वाट्सप् द्वारा अपि प्राप्तुम् अर्हन्ति एव। रसाणां प्रयोगः पश्यामः चेत् शृङ्गाररसस्य एव अधिकाधिकः प्रयोगः भवति। तस्य जन्मवृत्तान्तं पश्यामः चेत् ईसापूर्व प्रथमशताब्दे एव तस्य जन्मवृत्तान्तं भवति एव। ब्राह्मणजाते कविः आसीत्, एतत् भवति तस्य सामान्यवृत्तान्तम् इति। नैकेषु स्थानेषु पृच्छति अपि उपमा सम्राट् कः अस्ति इति प्रश्नः भवति। उपमा सम्राट् कः भवति, अतः वक्तुं पारयन्ति कालिदासः इति। पुनश्च एतदपि प्रष्टुमर्हति एव तस्य जीवनीवृत्तान्ततः परिचयतः। कविकुलगुरु नाम्ना कः प्रसिद्धः तत्र वक्तुम् अर्हन्ति कालिदासः। विक्रमादित्यस्य नवरत्नेषु अन्यतमः कः आसीत्,
तत्रापि पञ्चसप्तनाम्नानि नाम नाम तत्रापि चत्वारः विकल्पाः भवन्ति, तेषु एकं नामं चेतव्यमेव। अतः कालिदास इति वक्तुं शक्नुमः एव। तस्य सप्तकृतयः सम्प्रति नाम प्रसिद्धाः सन्ति। पश्यामः चेत् तेषु सप्तकृतिषु नाटकत्रयं, नाटकानां नैकेषु स्थानेषु रूपकमिति लिखितं भवति। नाटकमिति शब्दस्य प्रयोगः संस्कृतवाङ्मये न्यूनं भवति, तस्मिन् स्थाने एव अधिकाधिकं भवन्तः रूपकमिति शब्दस्य प्रयोगं द्रष्टुं पारयन्ति एव। अनन्तरं रूपकत्रयम् इत्युक्ते नाटकत्रयं, पुनश्च महाकाव्यद्वयं, तस्य महाकाव्यद्वयं भवति, एकं भवति कुमारसम्भवम्, अन्यमेकमस्ति रघुवंशं, पुनश्च अस्ति खण्डकाव्यं, मेघदूतम् एकं भवति खण्डकाव्यं, पुनश्च अन्यमेकं भवति ऋतुसंहारः इति। त्रीणि रूपकाणि सन्ति, यथा अभिज्ञानशाकुन्तलं भवति प्रथमं रूपकम् इत्युक्ते प्रथमं नाटकं, विक्रम उर्वशीयम् अन्यमेकं नाटकं भवति, तृतीय अस्ति मालविका अग्निमित्रम्, एतद् भवति तृतीयं नाटकम्। पश्यामः चेत् तत्र प्रथमकृति भवति तस्य ऋतुसंहारः। कालिदासस्य पृच्छति नैकेषु स्थानेषु कालिदासस्य प्रथमकृतिका अस्ति, वक्तुं पारयन्ति ऋतुसंहारः इति। प्रथमं महाकाव्यं किमस्ति, कुमारसम्भवम् इति तस्य प्रथमं महाकाव्यं भवति। कुमारसम्भवं क्षम्यतां, कुमारसम्भवं तस्य प्रथमं महाकाव्यं भवति। प्रथमं नाटकं यदि पश्यामः चेत् मालविका अग्निमित्रं तस्य प्रथमं नाटकं भवति। प्रसिद्धं नाटकं किमस्ति इति पृच्छति चेत् तत्र वक्तुं पारयन्ति अभिज्ञानशाकुन्तलं तस्य प्रथमं प्रसिद्धं नाटकं भवति इति। एकवारं पुनश्च श्रावयामि। प्रथमकृतिः अस्ति ऋतुसंहारः, ऋतुसंहारतः एव तस्य कृतीनां प्रारम्भः भवति। द्वितीय अस्ति प्रथमं महाकाव्यं भवति कुमारसम्भवः इति। तृतीय भवति प्रथमं रूपकम् इत्युक्ते प्रथमं नाटकं मालविका अग्निमित्रम् इति तस्य प्रथमं नाटकं भवति। प्रसिद्धं नाटकं किमस्ति, प्रसिद्धं नाटकं भवति अभिज्ञानशाकुन्तलं, तस्य प्रसिद्धं नाटकं भवति एव। अतः एतदेव भवति तस्य सामान्य नाटकतः कृतितः सामान्य परिचयः एव। नैकेषु स्थानेषु एतदपि प्रश्नः अपि भवति, के पञ्चमहाकाव्यानि भवन्ति इति। अत्र महाकाव्यद्वयं भवति, एकं भवति कुमारसम्भवः, द्वितीयः अस्ति रघुवंश, इतोपि तथैव अस्ति किरीटार्जुनीयम् एकं भवति, शिशुपालवद्धम् एकम् अन्यमेकं भवति। एवं प्रकारेण पञ्चमहाकाव्यानि समाजसम्प्रति अपि प्रसिद्धं भवति एव। पञ्चमहाकाव्येषु अपि नाम प्रश्नः भवितुम् अर्हन्ति एव, अतः पञ्चमहाकाव्ये अपि पञ्चमहाकाव्यानां विषये अपि सामान्यरूपेण ज्ञानं भवेत् एव। सम्प्रति एतेषां नाटकानां पुनश्च एतेषां कवितानाम् एतेषां काव्यानां विषये सामान्यरूपेण अपि अग्रे वयं चर्चां कुर्मः। प्रत्येकस्मिन् नाटकविषये, प्रत्येकस्मिन् काव्यविषये, प्रत्येकस्मिन् खण्डकाव्यविषये वयम् एकवारं पुनश्च सिंहावलोकनं कुर्मः एव। विस्तृतरूपेण तु भिन्नरूपेण पठामः कदाचित्, किन्तु अद्य सामान्यरूपेण वयं महाकाव्यानां पुनश्च खण्डकाव्यानां पुनश्च रूपकाणां विषये चर्चां कुर्मः एव। अत्र भवति महाकाव्यं भवति कुमारसम्भवं। कुमारसम्भवे किम् अस्ति, कुमारसम्भवस्य नायकः कः इत्यादि विषये चर्चयामः। रघुवंशं, रघु इति शब्दं तु श्रुत्वा जानन्ति एव किम् अस्य अर्थं भवति, अतः रघुवंशविषये अपि चर्चां कुर्मः। अनन्तरम् अस्ति अभिज्ञानशाकुन्तलम्। अभिज्ञानशाकुन्तलं विषये अपि चर्चां कुर्मः भिन्नरूपेण। विक्रम उर्वशीयम्, एतदपि एकं नाटकं भवति, एतस्मिन् विषये अपि चर्चां कुर्मः, किमस्ति विक्रम उर्वशीयम्। मालविका अग्निमित्रम्, एतस्मिन् विषये अपि चर्चयामः। खण्डकाव्यं द्वयं भवति, एकम् अस्ति मेघदूतं, प्रसिद्धं खण्डकाव्यं भवति, द्वितीय अस्ति ऋतुसंहारः। यतोहि खण्डकाव्यं मेघदूतं परिदृष्ट्वा नैकः कवयः किं कृतवन्तः नाम तादृशानि कवितानि अपि विरचितवन्तः। एकं दूतकाव्यं भवति, दूतकाव्यक्षेत्रे कश्चन अत्यन्तं महत्त्वपूर्ण योगदानम् आसीत् एव कालिदासस्य एव। एतादृशी रचना नैके अन्यत्र न दृश्यते एव। प्रारम्भं कुर्मः। सम्प्रति प्रारम्भिकसमये महाकाव्यानां विषये एव आलोचयामः एव। प्रारम्भिकं महाकाव्यम् अस्ति कुमारसम्भवः इति। प्रथमं महाकाव्यं भवति कुमारसम्भवः। प्रथमं महाकाव्यं भवति कालिदासस्य प्रथमं महाकाव्यं किमस्ति इति कुत्रचित् पृच्छति चेत् तत्र भवन्तः वक्तुम् अर्हन्ति प्रथमं महाकाव्यं भवति कुमारसम्भवः इति। यदि कुमारसम्भवं वयम् एकवारं पश्यामः चेत् नामं दृष्ट्वा एव वयं ज्ञातुं पारयामः कस्य जीवनविषये अत्र वृत्तान्तं, कस्य जन्मविषये, कस्य जीवनविषये अत्र वर्णितः अस्ति इति। कुमारः इति एतत् शब्दस्य अर्थं भवति कार्तिकेयः। कार्तिकेयस्य अन्य नाम भवति कुमारः अथवा स्कन्धः। स्कन्धेन कस्य निमित्तम् एतस्य जन्म भवति, तारकासुरस्य वधनिमित्तं कार्तिक अथवा स्कन्धस्य अथवा कुमारस्य जन्म भवति। अतः कुमारस्य सम्भवः इत्युक्ते जन्मः। कार्तिकेयस्य जन्म विषये अत्र मुख्यतः वर्णितः अस्ति। अतः एतस्य काव्यस्य नाम अस्ति कुमारसम्भवम् इति, कुमारसम्भवः इति। पुनश्च एकवारं वदामि, प्रथमं महाकाव्यं भवति एतत्। अत्र अधिकाधिकं वयं किं द्रष्टुं पारयामः, कुमारस्य जन्मविषये। कुमार इत्युक्ते
कार्तिकेयः कार्तिकेयः अथवा स्कन्धः भवति कुमारस्य अन्य अपरनामः। एतयोः पितरौ यदि चिन्तयामः चेत् यत्र भवति शिव पुनश्च इत्युक्ते महादेवः पुनश्च पार्वती। एतयोः पुत्रः भवति सुपुत्रः भवति कार्तिकेयः। तस्य जन्म किमर्थं भवति? तारकासुरस्य वधार्थम् एव तस्य जन्म भवति एव। पंचमहाकाव्येषु अन्यतमं कश्चन महाकाव्यं भवति कुमारसम्भवः। उक्तवान् पूर्वमेव पंचमहाकाव्यानि अस्माकं वर्तन्ते। प्रारम्भिकसमये भवति कुमारसम्भवः, पुनश्च रघुवंशः, अनन्तरं किरीटार्जुनीयं, शिशुपालवधः, एवं प्रकारेण पञ्चमहाकाव्यानि अस्माकं प्रसिद्धानि सन्ति एव। तथैव यदि पश्यामः चेत् अत्र कुमारसम्भवे अधिकाधिकं किं वर्णितम् अस्ति? प्रारम्भिकसमये हिमालयपर्वतस्य वर्णना अस्ति। यदि भवन्तः पश्यन्ति चेत् हिमालयपर्वतस्य विषये अत्र सम्पूर्णरूपेण प्रारम्भिकसमये वर्णनं भवति। यतोहि तस्मिन् समये महादेवः हिमालयपर्वते एव जपमग्नः आसीत्। अतः प्रारम्भिकसमये हिमालयस्य वर्णनं भवति। कुमारसम्भवे अपि भारतस्य वर्णनम् अपि भवति। भारतस्य प्राकृतिकपरिस्थितिं भौगोलिकस्थितिमपि कुमारसम्भवे वर्णनं भवति। तदनु अस्ति पार्वती तपस्या मुग्धं कर्तुं शिवं मुग्धं कर्तुं पार्वती तपस्यां करोति। अनन्तरं शिवपार्वती एतयोः विवाहविषये अपि अत्र वर्णनं भवत्येव। प्रारम्भिकसमये पश्यामः चेत् प्रारम्भिकक्षेत्रेषु हिमालयस्य वर्णनं भवति। अनन्तरम् अत्र यदि पश्यामः चेत् सर्गसङ्ख्या भवति 17। एतस्य मङ्गलाचरणम् अपि अस्माकं स्मरणे स्थापनीयं। मङ्गलाचरणं भवति अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। एकवारं पुनश्च वदामि एतस्य मङ्गलाचरणं किञ्चित् स्मरणे स्थापयन्तु। अत्र अस्ति इति पदम् आधारीकृत्य एव कालिदासः रचनां करोति एतस्य मङ्गलाचरणम्। अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। एतस्य मङ्गलाचरणं भवति एव। अत्र कुमारसम्भवे यदि वयं पश्यामः चेत् अत्र सर्गसङ्ख्या भवति 17। अत्र 17 सर्गसङ्ख्या भवति 17 एव। हिमालयस्य पुत्रविषये अपि अत्र वर्णितः भवति। अत्र हिमालयस्य पुत्रः अस्ति मेनका इति हिमालयस्य पुत्रस्य नाम भवति एव। पुत्रीविषये यदि पश्यामः चेत् पुत्र्याः नाम भवति पार्वती अथवा उमा। एतस्य पुत्र्याः नाम भवति एव। एकवारं पुनश्च कुमारसम्भवविषये सामान्यरूपेण संक्षेपेण एव चर्चयामः एव, यतोहि एतस्मात् सन्दर्भात् प्रश्नः सम्भवितुम् अर्हति एव। प्रथमं महाकाव्यं भवति कालिदासस्य, पञ्चमहाकाव्येषु अन्यतमं महाकाव्यं भवति एतदपि। अनन्तरमस्ति कुमारस्य जन्मविषये। कुमार इत्युक्ते कार्तिकेयः। कार्तिकेयस्य जन्मविषये पुनश्च तस्य तारकासुरस्य वधविषये उभयोः विषये अत्र मुख्यरूपेण वर्णितः भवति। कुमारस्य जन्म किमर्थं भवति इत्युक्ते कुमारस्य जन्म भवति एव तारकासुरस्य वधनिमित्तं। नैकेषु स्थानेषु प्रश्नः भवितुम् अर्हति एव, तारकासुरस्य वधार्थं कस्य जन्म भवति? तत्र भवन्तः उल्लिखितुम् अर्हन्ति एव तारकासुरस्य वधार्थं कुमारस्य अथवा कार्तिकेयस्य जन्म भवति एव। तस्य अपरः नाम भवति स्कन्धः इति। परवर्ती अस्ति स्कन्ध इत्युक्ते कार्तिकेय। स्कन्धपुराण 18 पुराणेषु अन्यतमं पुराणं भवति अपि स्कन्धपुराणः इति। स्कन्धपुराण इत्युक्ते कार्तिकेयपुराणः इति। पञ्चमहाकाव्येषु अन्यतमं महाकाव्यं भवति। मुख्यतः यदि पश्यामः चेत् अत्र अधिकाधिकरूपेण हिमालयस्य विषये वर्णनं भवति। हिमालयपर्वतस्य वर्णनम् अत्र मुख्यरूपेण अस्ति एव। पुनश्च किमस्ति? पार्वत्याः तपस्या विषये। अनन्तरं पार्वती प्रीतिभूत्वा एव शिवपार्वतयोः विवाहविषये अपि अत्र मुख्यरूपेण वर्णितः अस्ति एव। सर्गसङ्ख्या कति अस्ति? 17 सर्ग्या अस्ति एव। हिमालयपुत्र भवति मेनका, एतदपि प्रश्नः भवितुम् अर्हति। पुनश्च हिमालयस्य कन्या का अस्ति? हिमालयकन्या इत्युक्ते पार्वती। एका प्रहेलिका अपि प्रसिद्धं भवति। युधिष्ठिरस्य या कन्या नकुलेन विवाहिता सह पूजिता सह देवेन सा कन्या वरदास्तु मे। अत्र युधिष्ठिर इति शब्दस्य अर्थं भवति हिमालयः। युद्धे सर्वदा यः स्थिरं भवति स भवति हिमालयः। अतः तदनुगुणं तस्य कन्या भवति पार्वती इति। परवर्ती महाकाव्यं भवति, द्वितीयं महाकाव्यम् अस्ति, यस्य नाम भवति रघुवंशः इति। सम्प्रति रघुवंशविषये एव चर्चां कुर्मः एव। कालिदासस्य द्वितीयं महाकाव्यम् इति वक्तुं शक्नुमः। प्रसिद्धं महाकाव्यम् अस्ति। रामस्य सम्पूर्णम् इत्युक्ते वंशस्य वर्णनम् अत्र भवति एव। रामायणस्य आक्षरिक अनुवादं तु नास्ति। रामचन्द्रस्य एव वंशस्य सम्पूर्णरूपेण अत्र वर्णितः भवति एव। अन्य पञ्चमहाकाव्येषु एतदपि अन्यतमं महाकाव्यं भवति। रघु इत्युक्ते दशरथस्य पितामहः, रामचन्द्रस्य प्रपितामहः स भवति रघु इति।
तस्य वंशस्य विषये एव अत्र वर्णितः भवति एव। पश्यामः चेत् दिलीपस्य पुत्रः भवति रघु। अत्र कति सर्गाः सन्ति इत्युक्ते 19 सर्गाः सन्ति एव। पूर्वं वयं दृष्टवन्तः अस्माकं कुमारसम्भवे 17 सर्गाः आसन् एव। अत्र यदि पश्यामः चेत् अत्र सर्गसङ्ख्या भवति 19 एव। रघुवंशे यदि मुख्यतः सामान्यरूपेण सारांशरूपेण पश्यामः चेत् रघुवंशे जातानां राजानां नृपाणां विषये अत्र अधिकाधिक वर्णनं भवति। 29 राजानाम् अत्र विषये अत्र वर्णितं भवति एव। यदि पश्यामः चेत् अत्र मुख्यतः रघुवंशे 29 राजाः सन्ति। 29 एव पीढी इति भवति, तस्य एव वर्णनम् अत्र भवति एव। तस्य वंशस्य प्रथमराजा भवति दिलीपः। अनेकेषु स्थानेषु इक्ष्वाकुवंश इति भवन्ति, मनु इति अपि वदन्ति, किन्तु रघुवंशानुगुणं यदि पश्यामः चेत् रघुवंशस्य प्रथमराजा भवति दिलीपः इति। अस्माकम् उत्कलप्रदेशस्य +2 पुस्तके रघुवंशम् इति अपि सर्गमपि भवति, तदपि भवन्तः पठितुम् अर्हन्ति एव। प्रथमराजा भवति दिलीपः एव। पुनश्च अन्तिमराजा कः अस्ति रघुवंशे? अग्निवर्णः इति। प्रथमराजा अस्ति दिलीपः, अन्तिमराजा भवति अग्निवर्णः इति। राजा दिलीपः पुनश्च तस्य पत्नी सुदक्षिणा। एवम् अत्र प्रारम्भिकसमये भवति राजा दिलीपः तु महान् राजा अस्ति, महान् नृपः अस्ति, किन्तु तस्य एकोऽपि पुत्रः अपि न आसीत् एव, एकोऽपि सन्तति अपि न आसीत्। अतः देवगुरूणां निवेदनेन, देवगुरूणाम् आदेशेन, न तु निवेदनं, देवगुरूणां मार्गदर्शनेन राजा दिलीपः किं करोति? राजा दिलीपः पुनश्च तस्य पत्नी सुदक्षिणा एतौ मिलित्वा एव नन्दिनी धेनु भवति तस्य सेवां कुर्वन्ति। येन किं भवति? तस्य सेवाद्वारा, उभयोः सेवाद्वारा रघु इति पुत्रस्य जन्म भवति। भवन्तः द्रष्टुं पारयन्ति, रघुवंशम् इति पश्यन्ति चेत् तत्र प्रारम्भिकसमये दिलीप पुनश्च सुदक्षिणा एतयोः नन्दिनी नाम्ना धेनोः सेवादिविषये एव अधिकाधिकः वर्णनं भवति एव। अनन्तरं नन्दिनी धेनोः कृपया एव तस्य पुत्रस्य रघु इति। यदि मुख्यरूपेण पश्यामः चेत् रघुवंशस्य कश्चन अत्यन्त महान् राजा, महान् श्रेष्ठ राजा, महासम्राट् एव भवति रघु इति। रामात् अपि श्रेष्ठ आसीत् रघु, एवमपि जनानां मतं भवति एव। रघुवंशस्य यदि पश्यामः चेत् अन्यतम नाम भवति इक्ष्वाकुवंश इति। अनेकेषु स्थानेषु इक्ष्वाकुवंशीयः कः अस्ति इति रामचन्द्रः भवति, इक्ष्वाकुवंशीयः कः अस्ति रघुः अपि भवति एव। रघुवंशस्य अन्यपि नाम भवति इक्ष्वाकुवंश इति। सम्प्रति एतस्मिन् विषये अपि सामान्यरूपेण पश्यामः एव। रघुवंशस्य अपि यत् किमपि अस्ति अस्माकं, यथा तत्रापि कुमारसम्भवस्य मङ्गलाचरणम् आसीत्, अत्रापि तथैव मङ्गलाचरणम् एकं भिन्नं भवति। मङ्गलाचरणमपि किञ्चित् भवन्तः स्मरणे स्थापयन्तु। वागर्थौ विव सम्पृक्तौ वागर्थौ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र कथनस्य अभिप्रायः भवति, अत्रापि वाक् इति पदतः एव अत्र आरम्भः भवति रघुवंशस्य मङ्गलाचरणस्य एव। अस्तु, सम्प्रति अग्रे पश्यामः एव। दिलीप पुनश्च तस्य पत्नी सुदक्षिणा एतयोः पुत्रः भवति रघुः। रघु इति नाम वंश, रघुवंशस्य अपि अपरं नाम भवति इक्ष्वाकुवंश। एकवारमपि रघुवंशस्य सम्पूर्णं नृपाणाम् अपि भवन्तः अत्र नामानि द्रष्टुम् अर्हन्ति एव। यथा प्रथमराजा भवति दिलीपः, तदनु भवति रघुः, अजः, दशरथः, रामः, कुशः, अतिथि, निषध, नल, नभ, पुण्डरीक, क्षमधन्वा, देवानिक, अहिनगु, पारिपत्र, शिलः, उन्नाभ, ब्रजनाभ, शङ्खण, वृषिताश्व, विश्वशः, हिरण्यनाभ, कौसल्य, बहिष्ठ, पुत्र, पुष्य, ध्रुवसन्धि, सुदर्शन, अग्निवर्णः। प्रथमराजा भवति दिलीपः, अन्तिमनृपः भवति अग्निवर्णः। एवं प्रकारेण रघुवंशस्य एव वर्णना एव प्रारम्भिकरूपेण तस्य सम्पूर्णवंशस्य एव अत्र अधिकाधिकवर्णनं भवति एव। कस्य राजाविषये, कस्य नृपविषये अधिकाधिकवर्णनम् अस्ति, तेषां विषये भिन्नरूपेण चर्चां कुर्मः एव। सम्प्रति तस्य अन्येका कृतिः भवति अभिज्ञानशाकुन्तलम्। सम्प्रति नाटक महाकाव्यद्वयं विषये आलोचितवन्तः। इदानीं तस्य प्रसिद्धं नाटकं यदस्ति अभिज्ञानशाकुन्तलम्। यदर्थं ते नाम उपाधिं प्राप्तवन्तः कविकुलललाट मुकुटमणि इति। अतः तस्य प्रथम प्रसिद्धं नाटकसम्पर्के सम्प्रति चर्चयामः एव। तस्य नाम अस्ति अभिज्ञानशाकुन्तलम्। पश्यामः चेत् एतत् नाटकं भवति प्रसिद्धनाटकम्। एतस्य नाटकस्य नैकेषु भाषासु अपि अनुवादमपि अभवत् एव। यदि पश्यामः चेत् अभिज्ञानशाकुन्तलं नाटकं यथा
कुमारसम्भवः भवति स्कन्दपुराणतः गृहीतः भवति, पुनश्च रघुवंशः भवति रामायणतः गृहीतः भवति। तथैव अभिज्ञानशाकुन्तलं महाभारतस्य आदिपर्वतः एव गृहीतः अस्ति एव। महाभारतस्य आदिपर्व अस्ति ततः एव अयम् अभिज्ञानशाकुन्तलं नाटकं गृहीतः भवति एव। अत्र यदि पश्यामः चेत् अत्र नायकः कः अस्ति, दुष्यन्तः अत्र नायकः भवति। या नायिका भवति सा भवति शकुन्तला, एतस्य नायिका भवति। माता भवति मेनका, पुनश्च ऋषि अत्र एकः अस्ति, यस्य नाम अस्ति कण्व ऋषि। एकवारं पुनश्च सम्पूर्णविषयं सामान्यरूपेण संक्षेपेण श्रावयामि। प्रसिद्धं नाटकं भवति कालिदासस्य। महाभारतस्य आदिपर्वतः एव सङ्गृहीतः अस्ति। यः नायकः अस्ति दुष्यन्तः, पुनश्च तत्र नायिका भवति शकुन्तला। एतयोः किं भवति, प्रणयविवाहः भवति एव। प्रणयः भवति, अनन्तरमेव गन्धर्वविवाहः भवति। क्षम्यतां, प्रणयः इत्युक्ते प्रेम भवति, अनन्तरं गन्धर्वविवाहः अपि भवति एव। परवर्ती समये किं भवति, तृतीयक्षेत्रे भवति शकुन्तला एकस्मिन् समये विरहः भवति एव, इत्युक्ते अन्यमनस्कः भवति एव। तस्मिन् समये किं भवति, कण्व ऋषि प्रत्यावर्तति एव। तदनन्तरं स तत्र अभिशापं ददाति शकुन्तलयाः कृते, सा यम् अपि स्मरति सा ताम् आजीवनं विस्मरतु इति। एवं प्रकारेण अभिशापं स्वीकृत्य पुनश्च तस्यापि गमनं भवति दुष्यन्तस्य नायकस्य राज्यं प्रति। तत्र नायकः किं करोति, अथवा दुष्यन्तराजा तस्य प्रत्याख्यानं करोति। कस्य करोति, शकुन्तलयः प्रत्याख्यानं करोति एव। अन्ते पुनश्च उभयोः मेलनं भवति, यस्य नाम भवति शिशुवात्सल्यम् इति। तस्य एतयोः पुत्रः भवति, यस्य नाम अस्ति सर्वदमन इति। नैकेषु स्थानेषु भरत इति अपि भवति। अतः तस्य उभयोः मेलनेन तस्य पुत्रस्य अपि जन्म भवति, तस्य नाम सर्वदमन अथवा भरतः इति भवति। परवर्ती समये एव उभयोः मेलनम् अपि भवति एव। एतेषु इत्युक्ते शकुन्तलयः मातुः नाम अपि पश्यामः चेत् तस्य मातुः नाम भवति मेनका इति। ऋषि अपि भवति, तस्य नाम भवति कण्व ऋषि इति। कण्व ऋषि आश्रमे एव सः निवसति, अतः तदनुगुणमपि कण्व ऋषि इत्यपि तस्य नाम अपि भवति एव। नैकेषु समयेषु अपि पृच्छति अपि महाकवि कालिदासस्य प्रसिद्धं नाटकं किं, तत्र भवन्तः वक्तुम् आरयन्ति। प्रसिद्धं नाटकम् अभिज्ञानशाकुन्तलं। कस्मात् पर्वतः गृहीतः अस्ति, महाभारतस्य आदिपर्वतः गृहीतः अस्ति। नायकः कः अस्ति, दुष्यन्तः, नायिका का अस्ति, शकुन्तला। उभयोः मध्ये प्रणयविवाहः भवति, अनन्तरं प्रणयः भवति, अनन्तरं विवाहः भवति, पुनश्च उभयोः विरहः अपि भवति। प्रत्यक्षानपि करोति दुष्यन्तः शकुन्तलया, अनन्तरं पुनश्च मेलनं भवति। एतदेव एतस्य नाटकस्य सम्पूर्णं सारांशं भवति एव। अभिज्ञानशाकुन्तलनाटकात् कालिदासः महाकवि कविकुलललाट मुकुटमणि इत्यपि उपाधिम् अपि प्राप्तवान् एव। सम्प्रति अग्रे पश्यामः एव। परवर्ती नाटकमस्ति विक्रम उर्वशीयम् इति। भवन्तः नाटकं दृष्ट्वापि भवन्तः ज्ञातुं पारयन्ति नाटके नायकः कः, नायिका का इति। शृङ्गाररसस्य अधिकाधिकः प्रयोगः अस्ति, अतः प्रेमविवाहविषये वर्णितम् अस्ति एव। नाटकस्य नाम किम् अस्ति, विक्रम उर्वशीयम् इति। अत्र एकं किम् अस्ति, नाटकम् अथवा रूपकम् इति वक्तुं पारयामः। 5 अङ्कात्मक नाटकम् अस्ति एव। अत्र भवन्तः ज्ञातुं पारयन्ति कति अङ्कात्मक नाटकं भवति, 5 अङ्कात्मक नाटकं भवति। अत्र नायकः कः अस्ति, पुरुरवा। पुरुरवा इति अत्र नायकः भवति। अत्र नायिका या अस्ति तस्य नाम भवति उर्वशी इति। उभयोः मध्ये किं भवति, प्रेमविवाहः भवति एव। अनन्तरं पुनश्च मेलनं भवति इत्यादि विषये तत्र विक्रम उर्वशीयं नाटके एव अधिकाधिकः वर्णनं भवति एव। उभयोः विवाहः कथं भवति इत्युक्ते प्रेमविवाहः भवति एव। पुनश्च एकमस्ति अभिज्ञानशाकुन्तलम्, अन्यम् एकं नाटकम् अस्ति विक्रम उर्वशीयम् एव। अतः एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु एव। कालिदासस्य नाटकद्वयं किं किं तत् इत्युक्ते एकम् अस्ति अभिज्ञानशाकुन्तलं, प्रसिद्धं नाटकं संस्कृतसाहित्यक्षेत्रेषु। अन्यमेकं नाटकं भवति, यस्य नाम भवति विक्रम उर्वशीयम् एव। पुरुरवा यः अस्ति, एतस्य नाटकस्य नायकः अस्ति पुरुरवा। सः चन्द्रवंशीय राजा अस्ति। एतदपि किञ्चित् स्मरणे स्थापनीयं। पुरुरवा कस्य वंशस्य राजा अस्ति, पुरुरवा चन्द्रवंशीय राजा भवति इति भवन्तः वक्तुं पारयन्ति एव। परवर्ती कृति विषये पश्यामः। परवर्ती कृति अस्ति मालविका अग्निमित्रम्। नाटकत्रयं भवति, क्षम्यताम् अहं भ्रमवशात् नाटकद्वयम् इति उक्तवान्। एतावत्पर्यन्तं नाटकद्वयम् अपि अभवत् एव। प्रथमे आसीत् एव प्रसिद्धं नाटकं भवति, यस्य नाम वर्तते अभिज्ञानशाकुन्तलं। परवर्ती समये अस्ति विक्रम उर्वशीयम्। अनन्तरम् अस्ति एव मालविका अग्निमित्रम्। तृतीयं नाटकम् अथवा तृतीयं रूपकं भवति, यस्य नाम भवति मालविका अग्निमित्रम् इति। प्रथमं नाटकं भवति।
कालिदासस्य यत् किमपि कृतयः सन्ति तेषु कृतिषु एकं भवति तस्य किं खण्डकाव्यं प्रथमं भवति एकम्, एकं भवति महाकाव्यम् एकम्, अन्यम् एकं भवति एकं नाटकं। प्रथमं नाटकं भवति मालविका अग्निमित्रम् इति। एकवारं पुनश्च एतदपि स्मरणे स्थापयन्तु। तस्य प्रथमकृति भवति ऋतुसंहार खण्डकाव्य, प्रथमं महाकाव्यं भवति कुमारसम्भवः, पुनश्च प्रथमं नाटकं भवति मालविका अग्निमित्रमेव। अतः प्रथमं प्रसिद्धं नाटकं भवति, प्रसिद्धं तु नास्ति, प्रथमं नाटकं भवति मालविका अग्निमित्रं। प्रथमं काव्यं भवति, खण्डकाव्यं भवति अथवा कृति भवति ऋतुसंहार इति। पञ्च अङ्कात्मकनाटकम् अस्ति। एतदपि एतस्यपि अङ्कान् यदि पश्यामः चेत् अत्रापि 5 अङ्काः एव सन्ति। यथा तत्र विक्रम उर्वशी अपि यथा 5 अङ्काः आसन्, अत्रापि तथैव 5 अङ्कः एव अस्ति एव। अत्रापि रसस्य इति प्रयोगः पश्यामः चेत् अधिकाधिकः शृङ्गाररसस्य एव प्रयोगः भवति। यथा कालिदासस्य सर्वत्र एव त्रिषु नाटकेषु उभयोः महाकाव्येषु अथवा महाकाव्ययोः अथवा खण्डकाव्येषु सर्वत्र अपि शृङ्गाररसस्य एव प्रयोगः भवत्येव। पुनश्च उपमा अलङ्कारस्य प्रयोगः भवति। अत्र पश्यामः चेत् मालवदेशस्य राजकुमारी भवति मालविका। सर्वत्र एव शृङ्गाररसस्य प्रयोगः इत्युक्ते प्रणयविवाहः। मालवदेशस्य राजकुमारी भवति, यस्य नाम भवति मालविका। विदिशा राजा भवति अग्निमित्रं। विदिशा देशस्य राजा भवति अग्निमित्रम्। अग्निमित्रं पुनश्च मालविका, एतयोः प्रेमविवाह विषये वर्णनम् अत्र अधिकाधिकं भवत्येव। सम्पूर्णरूपेण एतस्य सारं यदि पश्यामः चेत् किं भवति, मालविका पुनश्च अग्निमित्रम्। अग्निमित्रं भवति विदिशा प्रदेशस्य राजा, पुनश्च मालविका भवति मालवदेशस्य राजकुमारी। एतयोः प्रेमविवाह विषये एव अत्र सम्पूर्णरूपेण प्रयोगः नाम नाटके एव दृश्यते एव। पुनश्च एकवारं स्मरणे स्थापयन्तु। मालविका अग्निमित्रं कालिदासस्य प्रथमं नाटकं भवति, 5 अङ्कात्मकनाटकम् अस्ति। अधिकाधिक शृङ्गाररसस्य प्रयोगः भवति। मालवदेशस्य राजकन्या भवति मालविका, विदिशा देशस्य राजकुमार भवति अग्निमित्रम्। एतयोः प्रेमविवाह विषये एव अत्र वर्णनं भवति एव। परवर्ती समये अस्ति मेघदूतम् इति। अन्यम् एकं भवति खण्डकाव्यं। प्रथमं दूतकाव्यम् अपि वक्तुं पारयामः। संस्कृतकाव्येषु प्रथमं दूतकाव्यं भवति मेघदूतमेव। मेघदूतविषये अपि सम्प्रति पश्यामः एव। एतदेकं किं भवति, खण्डकाव्यं भवति, पुनश्च गीतिकाव्यं भवति, पुनश्च दूतकाव्यं भवति। एतस्य नाम त्रयं भवति। एकं भवति खण्डकाव्यं, गीतिकाव्यं, दूतकाव्यम्। एवं प्रकारेण एतस्य नाम त्रयं भवति एव। अत्र यदि पश्यामः चेत् प्रारम्भिकसमये अलकापुरी इति स्थानस्य सम्पूर्णरूपेण वर्णनं भवति एव। रामगिरिपर्वते निवासकाले पत्नीं प्रति सन्देशं प्रेषणं। मेघदूत इति भवन्ति यदि काव्यं पठन्ति चेत् कश्चन यक्षः भवति। स यक्षः किं करोति, स्वगृहात् रामगिरि इति नाम्ना कश्चन पर्वते स निवसति। नूतनविवाहितः अस्ति, अतः पत्नीतः अपि विच्छेदः अस्ति। पत्नी अपि किं परित्यक्त्वा आगतवती एव, अभिशापकारणात् सप्रकारणात् एव। अतः सः स्वस्य पत्नीं प्रति सन्देशं प्रेषयति। रामगिरिपर्वते यदा सः निवसति तस्मिन् समये तस्य स्मरणेषु किमपि न आगच्छति। दूतरूपेण सः कं प्रेषयितुम् इच्छति, नाम मेघं सः दूतरूपेण प्रेषयितुम् इच्छति एव। अतः सः तस्य गृहं भवति अलकापुरी। रामगिरिपर्वततः सः मेघं दूतरूपेण सन्देशं पत्नीं प्रति सन्देशं प्रेषयति एव। यदा कालिदासः मेघदूतस्य रचनां कुर्वन्ति तस्मिन् समये ऋतुः भवति वर्षा ऋतुः एव। वर्षा ऋतुः एव मेघं भवति एव, न तु ग्रीष्मकाले अथवा शैत्यकाले। अतः वर्षा ऋतुतः एव विषयः सङ्गृहीतः भवति एव। मासं पश्यामः चेत् आषाढमासस्य एव। पूर्वमेघ पुनश्च उत्तरमेघ, एतत् भागद्वयं भवति। एकं भवति पूर्वमेघ, अनन्तरं भवति उत्तरमेघ। पूर्वमेघे किमस्ति, रामगिरि पुनश्च अलकापुरी, एतयोः वर्णनम् अस्ति। अनन्तरम् उत्तरमेघे यक्षस्य विरहदग्धसन्देशः वर्णितं भवति एव। प्रारम्भिकसमये सः कालिदासः किं करोति, सम्पूर्णं भारतवर्षम् एव वर्णनं करोति। अत्र पश्यामः चेत् कालिदासस्य विषये तथा नास्ति एव। मेघं दूतरूपेण प्रेषणविषये मुख्यं नास्ति, मुख्यम् अत्र भवति भारतस्य वर्णनम् अत्र भवति। मेघदूतकाव्ये कालिदासः भारतस्य वर्णनं करोति एव। रामगिरिपर्वततः अलकापुरीपर्यन्तं कथं गन्तव्यं, प्रत्येकस्य स्थानस्य महिमा विषये वर्णनं करोति एव। अतः पूर्वमेघे रामगिरि अलकापुरी विषये वर्णनं भवति, उत्तरमेघे यक्षस्य विरहदग्ध सन्देशं नीत्वा आगमनविषये वर्णनं भवति एव। एतदासीत् एव मेघदूतम् इति। प्रथमं दूतकाव्यम् आसीत्, प्रथमं खण्डकाव्यम् आसीत्, गीतिकाव्यमपि आसीत्। सम्प्रति पश्यन्तु
कालिदासस्य प्रथमा कृतिः आसीत् यस्य नाम अस्ति ऋतुसंहार इति। अत्र भवन्तः ऋतुसंहार इति नाम दृष्ट्वा भवन्तः तस्य वर्णनविषये ज्ञातुं पारयन्ति। अत्र कस्मिन् विषये अधिकाधिकं वर्णितं भवति तद्वपि भवन्तः ज्ञातुं पारयन्ति। अत्र ऋतुसंहार इति यदि काव्यं भवन्तः पश्यन्ति अत्र अधिकाधिकरूपेण ऋतूनां विषये एव वर्णनं भवति एव। एतदपि एकं किम् अस्ति खण्डकाव्यं भवति। एतदपि किं भवति कालिदासस्य प्रथमकृतिः भवति इति। अत्र कति सर्गाः सन्ति अत्र 6 सर्गाः सन्ति। तत्र मेघदूतं किम् अस्ति भागद्वयम् आसीत् उत्तरमेघ पूर्वमेघः इति पूर्वमेघ उत्तरमेघः इति। किन्तु अत्र यदि पश्यामः चेत् अत्र 6 सर्गाः सन्ति। यथा महाकाव्येषु आसीत् 19 सर्गाः 17 सर्गाः तथैव अत्र सर्गाणां संख्या किम् अस्ति 6 सर्गाः सन्ति। नाटकेषु 7 अङ्काः आसन् 5 अङ्काः आसन् तथैव अत्र किम् अस्ति 6 सर्गाः सन्ति। अत्र ऋतूनां विषये समाहारः दृश्यते। ऋतूनां समाहारः ऋतुसंहारः भवति। ऋतूनां विषये अत्र सम्पूर्णरूपेण वर्णितं भवति अतः एतस्य नाम अस्ति ऋतुसंहारः इति। आरम्भः भवति ग्रीष्म ऋतुतः अन्ते वर्षा ऋतुपर्यन्तं वर्णितः भवति एव। ग्रीष्म ऋतुतः अनन्तरं सन्ने सन्ने गच्छति ग्रीष्म ऋतुः आगच्छति पुनश्च वसन्त हेमन्त एतेषु प्रत्येकेषु ऋतुविषये एव अत्र सम्पूर्णरूपेण वर्णनं भवति एव। ऋतुसंहार कालिदासस्य प्रथमकृतिः भवति एव। एतत् खण्डकाव्यं भवति 6 सर्गाः सन्ति। ऋतूनां समाहारविषये वर्णनं भवति। कालिदासस्य एतदपि वाक्यं प्रसिद्धं भवति अस्ति कश्चित् वाग्विशेषः इति। किमस्ति एकवारम् अवगच्छन्तु। अस्ति कश्चित् वाग्विशेषः एतत् पदत्रयं स्वीकृत्य कालिदासः स्वस्य रचनां प्रारम्भं करोति। अस्ति इति पदं समाधृत्य कालिदासः कुमारसम्भवस्य रचनां करोति। किमस्ति तत्र अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इत्युक्ते कालिदासस्य यद् कुमारसम्भवः अस्ति तस्य प्रथमं वाक्यं भवति प्रथममङ्गलाचरणस्य प्रथमं वाक्यं भवति अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इति। तथैव परवर्ती काव्यं भवति मेघदूतम् इति। मेघदूतम् इति भवन्तः पश्यन्ति मेघदूते किमस्ति कश्चित् इति पदं भवति। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमर्तः स्थापेन तङ्गमितमहिमा वर्षभुज्येन भर्तुः। तत्र भवन्तः द्रष्टुमर्हन्ति कश्चित् इति प्रथमं पदं भवति एव। कुत्र अस्ति मेघदूते अस्ति। परवर्ती समये अस्ति रघुवंशः। रघुवंशात् अपि प्रथमं वाक्यं भवति वागार्थोऽपि सम्पृक्तो वागार्थ प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरो इत्युक्ते वदामः चेत् अस्ति कश्चित् वाग्विशेषः एतत् पदं वाक् इति एतत् पदत्रयं स्वीकृत्य कालिदासः स्वस्य रचनां प्रारम्भं करोति। अनेन वयं ज्ञातुं पारयामः तस्य रचनाशैली कीदृशी आसीत् तस्य चिन्तनशैली कीदृशी आसीत्। पदत्रयं स्वीकृत्य रचनां प्रारम्भं करोति। एतदासीत् एव। कालिदाससन्दर्भे अपि नैकाः प्रश्नाः भवन्ति तस्य काचित् यत्र सामान्यरूपेण उल्लिखितापि सन्ति। प्रसिद्धिदृष्ट्या किं नाटकं रम्यं वक्तुं पारयामः। प्रसिद्धिदृष्ट्या प्रसिद्धं नाटकं भवति अभिज्ञानशाकुन्तलं। कालिदासस्य रचनाशैली कीदृशी तस्य रचनाशैली भवति वैदर्भी अथवा लाठी इत्यपि भवति। अभिज्ञानशाकुन्तलम् एकं किं भवति नाटकम् अथवा रूपकं भवति। कश्चित् पदेन आरब्धं काव्यं किमस्ति कश्चित् पदेन आरब्धं काव्यं भवति मेघदूतम्। उपमा कस्य निमित्तं प्रयुक्तं भवति कालिदासस्य कृते। अस्ति इति पदेन आरब्धं काव्यं किमस्ति कुमारसम्भवः इति। मित्राणि एतदेव सत्रमासीत् यत्र वयं चर्चां कृतवन्तः कालिदासस्य जीवनसम्पर्के। पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं वधु संस्कृतं वन्दे मातरम्। धन्यवादः मित्राणि।